ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रियः कुरूणाम् अधिपस्य पालनीं प्रजासुवृत्तिं यमजं तवेदितं सुवर्णलिङ्गी विजितः समाययौ युधिष्ठिरं द्वैतवने वनेचरः विधाय रक्षान् परितः परेतरान् विधाय रक्षान् परितः परेतरान् विधाय रक्षान् परितः परेतरान् अशङ्किताकारमुपैति शङ्कितः अशङ्किताकारमुपैति शङ्कितः अशङ्किताकारमुपैति शङ्कितः क्रियापवर्गेष्वनुजीविसात्कृताः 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 कृतज्ञताम् अस्य वदन्ति सम्पदः कृतज्ञतामस्य वदन्ति सम्पदः कृतज्ञतामस्य वदन्ति सम्पदः विधाय रक्षान् परितः रक्षान् परितः परेतरान् अशङ्किताकारम् उपैति क्रियापवर्गेषु अनुजीविसात्कृताः कृतज्ञताम् अस्य वदन्ति सम्पदः वदन्ति उपैति आदौ वदन्ति काः वदन्ति अनुजीविसात्कृताः అది విశేషణం సంపదః వదంతి సంపదః కీదృశ్యः సంపదः అనుజీవిసాత్కృతాः అనుజీవిసాత్కృతాः సంపదः వదంతి కాం వదంతి कृतज्ञताम् केषु क्रियापवर्गेषु कस्य कृतज्ञतां वदन्ति तर्हि क्रियापवर्गेषु अनुजीविसात्कृताः सम्पदः क्रियापवर्गेषु अस्य कृतज्ञतां वदन्ति क्रियापवर्गेषु पुनः उच्यते वा न द्विवारम् उच्यते वा न अनुजीविसात्कृताः सम्पदः क्रियापवर्गेषु अस्य कृतज्ञतां वदन्ति अनन्तरम् उपैति नाम किं प्राप्नोति इत्यर्थः कः कमुपैति रक्षान् शङ्किताकारम् अशङ्किताकारम् उपैति किं कृत्वा विधाय रक्षान् विधाय तर्हि परितः विधाय रक्षान् परितः विधाय रक्षान् कथं भूतान् परेतरान् परेतरान् रक्षान् परितः विधाय तर्हि शङ्कितः सः परितः परेतरान् रक्षान् विधाय अशङ्किताकारम् उपैति
अनुजीवि सात्कृताः सम्पदः क्रियापवर्गेषु अस्य कृतज्ञतां वदन्ति। परे परितः शङ्कितः सः परितः परेतरान् रक्षान् विधाय अशङ्किताकारम् उपैति। अनुजीविसात्कृताः सम्पदः क्रियापवर्गेषु अस्य कृतज्ञतां वदन्ति। इदानीं पूर्वस्मिन् श्लोके दण्डविषये सः उक्तवान् कथं दण्डम् उपयोगं करोति, दण्डस्य उपयोगं कथं करोति इति। इदानीं सामविषये, सामनः नाम भेदविषये, नाम चतुर्वृत्तमुक्तं सामभेददानदण्डोपायाः इति। उपायेषु अन्यतमम् इदानीं भेदं, भेदकौशलं तस्य कथमस्ति इति तत्र दर्शयति। सः आदौ शङ्कितः, शङ्कितः नाम किं, शङ्कां करोति सर्वदा। So he is doubting, that is his job, because he cannot take it for granted anything. अतः सर्वत्र अविश्वस्तजनाः भवेयुः, तत्र राज्यस्य पतनार्थं सर्वदा कार्यं भवत्येव। Someone or the other will be plotting something in order to destabilize the government. So therefore he has to be doubtful about everything many times. तर्हि शङ्कितः सः, अविश्वस्तः सः, परितः, परितः नाम किं, सर्वत्र, internally and externally, स्वपरमण्डले, in his country and out of his country, both the places. परितः सर्वत्र, परेतरान् रक्षान् विधाय, परेतरान् नाम आत्मीयान्, so who are very close to him, or who are his confident, who in whom he has confidence, or who are the well-wishers of the king. So tadrishan paretaraन् rakshan, rakshan ityasya rakshakan, so who protect, the protectors. So who are they? Mantri Gupti, Mantri Kim Mantrana Gupti Samarthyan. So therefore it is essentially those people who can like the ambassadors. Now we have ambassadors, right? Diplomats. So diplomats and spies. So who are his well-wishers? So Tadrishan Rakshan Rakshakan Vidhaya Niyojayitva. So he put them in places. By doing so, Ashankitakaram Upaiti. Ashankitakaram. Tarhi saha Nishankaha. Nama Ashankitakaram nama kim Avishwastopi saha Vishwasta Vadeva Vyavaharan Paramukheneva Paran Bhinatti. So even though he is Shankitaha, he is doubtful inside, but he doesn't show that doubt outside while working. Swayam avishwastopi vishwasta vadeva vyavaharan. Actually, his opponents will be actually expecting him to express his doubtfulness, but he doesn't show that doubtfulness on his face. By doing so, he creates a bheda. Bheda means what? The division among his enemies. So they think that they want to every time overpower this king, but he doesn't show any doubtfulness that whether they can overpower him or not. He will put face as if he can take those pressures and he can retaliate. So therefore, the enemies, they will not unite together. Therefore, the enemies will not unite together. Tarhi tatha ashankitakaram upaiti. And not only that, how is he taking care of these people, these Rakshakan? So he says, Anujivi satkritaha sampadaha. Sampadaha means what? Sampad is what? Wealth. Anujivi satkritaha. Anujivinaha. So who are Anujivi? Anujivis are subordinates. So people who work under you. Anujivi satkritaha. The wealth that is being experienced by the subordinates. Okay?
that wealth is actually expressing its kritagnyata, its gratitude when kriya apavargeshu, when the work is done. So therefore, what does that mean? Sampadaha kritagnatam vadanti ityasya kah abhiprayah? Can really wealth express gratitude? Wealth is a jada padartha. It cannot express gratitude. तर्हि संपदः कृतज्ञतां वदन्ति इत्यस्य अभिप्रायः कः? संपत् येन स्वीकृतं, whoever is actually subject to wealth at the end of their work, they are expressing their gratitude. So therefore, because no one will be on your side unless they have some incentive, right? Not that idealistically everyone will work. Many people will work for the sake of money. So therefore, if you are having a good team, you need to pay them well in order to stay with you at all the times. So in this way, he is actually maintaining the Bheda Upaya. विधाय ल्यबन्त अव्ययपदं रक्षान् नकारान्त पुंलिंग रक्षान् is रक्षः रक्षौ रक्षाः. ओके अकारान्त पुंलिंग रक्ष शब्दस्य द्वितीय भक्ति बहुवचनान्तं रूपं परितः अव्ययपदं परेतरान् अकारान्त पुंलिंग परेतर शब्दस्य द्वितीय भक्ति बहुवचनान्तं रूपम् अशंकिताकारम् अकारान्त पुंलिंग अशंकिताकार शब्दस्य द्वितीय भक्ति एकवचनान्तं रूपम् उपैति उप इत्युपसर्गपूर्वक इण् गतौ इति धातोः लटि प्रथमपुरुषे एकवचनं. शंकितः अकारान्त पुंलिंग शंकित शब्दस्य प्रथम विभक्ति एकवचनान्तं रूपं क्रियापवर्गेषु अकारान्त पुंलिंग क्रियापवर्ग शब्दस्य सप्तमी विभक्ति बहुवचनान्तं रूपं अनुजीवि सात्कृताः आकारान्त स्त्रीलिंग अनुजीवि सात्कृता शब्दस्य प्रथमा विभक्ति बहुवचनान्तं रूपं कृतज्ञताम् आकारान्त स्त्रीलिंग कृतज्ञता शब्दस्य द्वितीय विभक्ति एकवचनान्तं रूपम् अस्य मकारान्त पुंलिंग इदं शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं वदन्ति पदव्यक्तायां वाचि पदव्यक्तायां ब्रूं ब्रवीति न वदति. ओके. लटि प्रथमपुरुषे एकवचन बहुवचनान्तं रूपं संपदः तकारान्त स्त्रीलिंग संपत् शब्दस्य प्रथमा विभक्ति बहुवचनान्तं रूपं क्रियापवर्गेषु अशंकिताकारम् शंकिताकारम् अस्य न अशंकितः न शंकितः अशंकितः अशंकितस्य आकारः अशंकिताकारः तम् अशंकिताकारम्. ओके. क्रियायाः अपवर्गः क्रियापवर्गः तेषु क्रियापवर्गेषु अनुजीविभिः सात्कृताः अनुजीवि सात्कृताः. सात्कृताः इत्यस्य कः आशयः? अधीनीकृताः. सात्कृताः नाम किम् इत्युक्तौ अनुजीवि अधीनीकृताः, वृत्त्य अधीनतां गताः इत्यर्थः. यथा आत्मसात् इति उच्यते. आत्मसात् करणं नाम किम्? आत्मा स्वायत्तीकरणम् इत्यभिप्रायः, आत्माधीनत्वं तथा. नाम तेषाम् अधीने जातमित्यभिप्रायः. सम्पदः इदानीं केषाम् अधीने सन्ति? अनुजीविनाम् अधीने सन्ति इत्यभिप्रायः. तर्हि सात्कृता इति नाम धातुप्रयोगः वा अथवा शब्दः?
न शब्दः एव परं धातुना एव उत्पद्यते खलु। यथा अणुजीविनां अणुजीविभिः सात्कृता इति उच्यते खलु, अतः सात् इत्यस्य कश्चित् प्रत्ययः तदेव द्रष्टव्यम् एवं द्रष्टव्यं। साति प्रत्ययः इत्युक्तं खलु, देये त्राच इति साति प्रत्ययः, साति इति प्रत्ययः तद्वशात्, नाम क्री धातोः प्रायः अयं प्रत्ययः। एकवारं पश्यामः। विधाय रक्षान् परितः परेतरान शङ्किताकारमुपैति शङ्कितः क्रियापवर्गेष्वनुजीविसात्कृताः कृतज्ञतामस्य वदन्ति सम्पदः। ओके।